सर्वेभ्यः सुप्रभातं। तर्कभाषाकक्षां प्रति सर्वेषां हार्दं स्वागतं। मङ्गलश्लोकं वदामः। बालोऽपि यो न्यायेन ये प्रवेशम् अल्पेन वाञ्छत्यलसश्रुतेन संक्षिप्य युक्त्यन्विततर्कभाषा प्रकाश्यते तस्य कृते मयेषा। द्रवत्वपर्यन्तम् अस्माभिः यः पाठे दृष्टमासीत्, तदनन्तरं स्नेहः इति विषये अत्र व्याख्यानं क्रियते। अत्र तर्कसङ्ग्रहे स्नेहः इत्यस्य लक्षणम् एवं दर्शितमस्ति। चूर्णादिपिण्डीभावहेतुः इति। अत्र एषः स्नेहस्य अन्यविधं लक्षणं वदति। स्नेहः चिक्कणता, जलमात्रवृत्तिः, कारणगुणपूर्वको गुरुत्वादिवत् यावद्द्रव्यभावी इति एतस्य विषये व्याख्यानं क्रियते। अत्र आङ्ग्लभाषायां तस्य आय्लिनेस् इति व्याख्यानं कृतमस्ति। स एव स्नेहः इति। स्नेहः चिक्कणता अथवा चूर्णादिपिण्डीभावहेतुः। वयं पिष्टं यदा योजयामः, यत्र तत्र पिष्टमेलने यत् कारणीभूतं भवति स एव स्नेहः इति उच्यते। जलमात्रवृत्तिः। नैयायिकानां मते सः जले वर्तते, जले एव वर्तते, अन्यत्र कुत्रापि नास्ति। कारणगुणपूर्वकः, तस्य कारणस्य ये गुणाः सन्ति, कारणगुणपूर्वकः गुरुत्वादिवत् यावद्द्रव्यभावी। अयं यः स्नेहः अस्ति सः गुणः यावद्द्रव्यभावी, द्रव्यं यावत्पर्यन्तं तिष्ठति तावत्पर्यन्तं सः तिष्ठति। गुरुत्वादिवत्, गुरुत्वं यथा भवति तद्वत् एषः स्नेहः अपि यावद्द्रव्यभावी, द्रव्यनाशपर्यन्तं तिष्ठति इति स्नेहस्य लक्षणम् अत्र कथ्यते। तदनन्तरं शब्दस्य विषये उच्यते। शब्दः श्रोत्रग्राह्यः गुणः, आकाशस्य विशेषगुणः। ननु कथमस्य श्रोत्रेण ग्रहणं? यतः भेर्यादिदेशे शब्दः जायते, श्रोत्रं तु पुरुषदेशे अस्ति। सत्यं, भेर्यादिदेशे जातः शब्दः वीचीतरङ्गन्यायेन कदम्बमुकुलन्यायेन वा सन्निहितं शब्दान्तरम् आरभते। स च शब्दः शब्दान्तरमिति क्रमेण श्रोत्रदेशे जातः अन्त्यः शब्दः श्रोत्रेण गृह्यते। नाद्यः नापि मध्यमः। एवं वंशे पाठ्यमाने दलद्वय विभागदेशे जाते शब्दः दलद्वय विभागदेशे जातः शब्दः शब्दान्तरारम्भक्रमेण श्रोत्रदेशे अन्यं शब्दं जनयति। यः अन्त्यः शब्दः श्रोत्रेण गृह्यते। नाद्यः नापि मध्यमः। भेरी शब्दः मया श्रुतः इति धीस्तु भ्रान्ति एव इति एकविधं निरूपणं करोति, पुनः अन्यविधमपि अग्रे दर्शयति। अत्र एते प्रश्नम् एवं स्वीकुर्वन्ति। शब्दः इति आकाशस्य गुणः, आकाशस्य विशेषगुणः इति कथम् इति पूर्वपक्षः अत्र स्वीक्रियते। नैयायिकाः वदन्ति शब्दः श्रोत्रग्राह्यः गुणः इति। शब्दः इति यः गुणः अस्ति सः श्रोत्रग्राह्यः, श्रोत्रेन्द्रियेण ग्राह्यः इति। आकाशस्य विशेषगुणः। तर्कसङ्ग्रहेऽपि उक्तं शब्दगुणकम् आकाशम् इति। तत्र ते प्रश्नं कुर्वन्ति, ननु कथमस्य श्रोत्रेण ग्रहणं? श्रोत्रेण ग्रहणमिति कथं भवन्तः वक्तुमर्हन्ति? यतः भेर्यादिदेशे शब्दः जायते। कोऽपि यदि भेरीवादनं करोति, भेरी यत्र अस्ति तस्मिन् प्रदेशे शब्दः जायते। कथं भवन्तः श्रोत्रग्राह्यः गुणः इति वदन्ति? कथं तत्र तथा भवद्भिरुच्यते इति प्रश्नः। किमर्थं तथा आक्षेपस्य कारणं किमस्ति? श्रोत्रं तु पुरुषदेशे अस्ति, भेर्यादिदेशे शब्दः जायते। भेरी अन्यत्र अस्ति,
श्रोत्रम् अन्यत्र अस्ति। अतः कथं तत्र कार्यकारणभावः वक्तुं शक्यते? तदा तत्र समाधीयते सत्यं भेर्यादिदेशे जातः शब्दः वीचीतरङ्गन्यायेन। वीचीतरङ्गन्यायः अत्र स्वीक्रियते। यथा समुद्रे तरङ्गाः भवन्ति, यथा एकः तरङ्गः अन्यमन्यं तरङ्गं जनयति इति समुद्रे यथा अस्माभिः दृष्टमस्ति, तथैव भेर्यादिशब्दे जाते भेर्यादिदेशे जातः शब्दः शब्दान्तरम् आरभते। एकः शब्दः अन्यं शब्दं प्रति कारणं, सः शब्दः अन्यं शब्दं प्रति कारणं, स च शब्दः शब्दान्तरमिति क्रमेण श्रोत्रदेशे जातः अन्त्यः शब्दः श्रोत्रेण गृह्यते इति एकः शब्दः अन्यं कारणम् इति क्रमेण श्रोत्रेन्द्रियसमीपे जातः अन्त्यः शब्दः श्रोत्रदेशे जातः अन्त्यः शब्दः श्रोत्रेण गृह्यते। न आद्यः आरम्भे विद्यमानः शब्दः नापि मध्यमः एवम् अपि न। तथैव अन्यत् उदाहरणं ददाति। एवं वंशे पाठ्यमाने वंशशब्दः यः भवति वेणुशब्दः, तस्य अपि यदा पाठ्यमाने दलद्वय विभागदेशे जातः शब्दः, सः यः प्रथमशब्दः अस्ति, शब्दान्तर आरम्भक्रमेण सः शब्दः अन्यं शब्दं जनयति इत्येवं क्रमेण श्रोत्रदेशे अन्त्यं शब्दं जनयति। यः अन्त्यः शब्दः श्रोत्रेण गृह्यते, न आद्यः नापि मध्यमः। तर्हि अस्माकं प्रतीतिरस्ति खलु भेरीशब्दः मया श्रुतः इति। भेरीशब्दः मया श्रुतः इति धिस्तु भ्रान्त्या एव इति सः कथयति। तदनन्तरम् अन्येन क्रमेण पुनः शब्दस्य साधनं क्रियते। भेरीशब्दोत्पत्तौ भेर्याकाशसंयोगः असमवायिकारणम्। भेरीशब्दः उत्पन्नः, भेरीशब्दस्य उत्पत्तिः जाता, तत्र असमवायिकारणं किम् इति चेत् भेरी आकाशसंयोगः असमवायिकारणम्। भेरीताडनं कृतं, भेरीदण्डसंयोगः जातः, तद् निमित्तकारणम्। एवं वंशपाठनात् चटचटशब्दोत्पत्तौ वंशदलाकाशविभागः असमवायिकारणम्। अत्र वंशदण्डः यः अस्ति, नाम वेणुः यस्मात् क्रियते सः वंशवृक्षः यः अस्ति, तस्य पाठनात्, तस्य विभागात्, विदारणात् चटचटशब्दोत्पत्तौ, चटचट इति शब्दः उत्पद्यते। तत्र किं भवति इत्युक्ते वंशदलस्य आकाशविभागः असमवायिकारणम्। वंशदलस्य विभागः भवति, नाम वंशदलस्य आकाशस्य विभागः भवति, सः असमवायिकारणम्। दलद्वयविभागः निमित्तकारणम् इति। इत्थम् आद्यशब्दः संयोगजः विभागजो वा। पूर्वतन उदाहरणे संयोगजः भेरीदण्डसंयोगः। अत्र वंशपाठनात् यः शब्दः उत्पद्यते सः विभागजः। अन्त्यमध्यमशब्दास्तु शब्द असमवायिकारणकाः अनुकूलवातनिमित्तकाः। यथा उक्तं वैशेषिकसूत्रेऽपि उक्तमस्ति, द्वितीयाध्याये 31तमं सूत्रं, संयोगात् विभागात् शब्दात् शब्दनिष्पत्तिः इति। आद्यादीनां सर्वशब्दानाम् आकाशमेव समवायिकारणम्। कर्मबुद्धिवत् अस्य त्रिक्षणावस्थायित्वं च। तत्र आद्यमध्यमशब्दाः कार्यशब्दनाश्याः, अन्त्यस्तु उपान्त्येन, उपान्त्यस्तु अन्त्येन इति। उपान्त्यस्तु अन्त्येन सुन्दोपसुन्दन्यायेन नश्येते। इदञ्च अयुक्तम्। उपान्त्येन त्रिक्षणावस्थायिना अन्त्यस्य द्वितीयक्षणमात्र अनुगामिना तृतीयक्षणे च असता अन्त्यनाशजनन असम्भवात्। तस्मात्
उपान्त्यनाशादेव अन्त्यनाशः। पुनः तृतीयं पक्षम् उपस्थापयति विनाशित्वं च शब्दस्य अनुमानात्। तथा हि शब्दः अनित्यः सामान्यवत्वे सति अस्मदादिबाह्येन्द्रियग्राह्यत्वात् घटवत् इति। शब्दस्य अनित्यत्वं साध्यम्। अनित्यत्वं च विनाशावच्छिन्न स्वरूपवत्वं न तु विनाशावच्छिन्न सत्तायोगित्वं। प्रागभावे सत्ताहीने अनित्यत्वाभाव प्रसंगात्। सामान्यवत्वे सति अस्मदादिबाह्येन्द्रियग्राह्यत्वं हेतुः। इन्द्रियग्राह्यत्वाद् इत्युच्यमाने आत्मन् व्यभिचारः स्यात्, अत उक्तं बाह्येति। एवमपि योगिबाह्येन्द्रियेण ग्राह्ये परमाण्वादौ व्यभिचारः स्यात्, अतः योगिनिरासार्थमुक्तम् अस्मदादि इति। किं पुनर्योगिसद्भावे प्रमाणम् उच्यते? परमाणवः कस्यचित् प्रत्यक्षाः प्रमेयत्वात् घटवत् इति। तथापि सामान्यादिना व्यभिचारः, अत उक्तं सामान्यत्वे सामान्यवत्वे सति इति। सामान्यादित्रयस्य निस्सामान्यत्वात्। इत्येवं प्रकारेण आकाशनिरूपणं सः करोति। अत्र द्वितीयभागे सः यदा निरूपणं करोति भेरीदण्डसंयोगः निमित्तकारणं, नाम तत्र संयोगः कारणं विभागः कारणम् इति कश्चन पक्षः स्वीकृतः। संयोगात् विभागात् शब्दात् शब्दनिष्पत्तिः, एकस्मात् शब्दात् अन्यः शब्दः निष्पद्यते इति मतम् अत्र उक्तम्। तत्र कश्चन पूर्वपक्षः मध्ये स्वीकृतः। तत्र आद्यमध्यमशब्दाः कार्यशब्दनाश्याः इति किञ्चन मतं स्वीकृतम्। प्रथमशब्दः उत्पद्यते, ततः द्वितीयशब्दः, ततः तृतीयशब्दः इति यत् मतम् उक्तं, तत्र मध्ये कश्चित् वदति तत्र आद्यमध्यमशब्दाः कार्यशब्दनाश्याः। कार्यशब्दः यः अस्ति, यः अन्त्यशब्द अग्रिमशब्दः, तेन पूर्वपूर्वशब्दाः नाश्यन्ते इति कश्चन तत्र पूर्वपक्षं करोति। अन्त्यस्तु उपान्त्येन, उपान्त्यस्तु अन्त्येन इति एवं क्रमेण विपरीतक्रमेण नश्यति इति पूर्वपक्षं कश्चन करोति। तत्र सः वदति इदञ्च अयुक्तम्, एतादृशं मतम् अयुक्तम्। उपान्त्येन त्रिक्षणावस्थायिना अन्त्यस्य द्विक्षणमात्र अनुगामिना तृतीयक्षणे च असता अन्त्यनाशजनन असम्भवात्। तस्मात् उपान्त्यनाशादेव अन्त्यनाशः इति। तत्र अग्रिमेण पूर्वपूर्वस्य नाशः इति अयुक्तम्। न्यायमते ज्ञानं द्विक्षणावस्था एव। अतः सः वदति उपान्त्येन, यः अन्तिमात् पूर्वमस्ति, उपान्त्येन त्रिक्षणावस्थायिना अन्त्यस्य द्वितीयक्षणमात्र अनुगामिना तृतीयक्षणे च असता अन्त्यनाशजनन असम्भवात्। अतः अग्रिमः यः अस्ति अग्रिमेण पूर्वस्य नाशः इत्यादि वक्तुं न शक्यते। तस्मात् उपान्त्यनाशादेव अन्त्यनाशः इति। पूर्वतनं यदा नश्यति तदनन्तरमेव अग्रिमं नश्यति इत्येव अस्माभिः पूर्वं यथा पठितं तथैव स्वीकर्तव्यम्। एकः शब्दः अन्यं शब्दं जनयति, तदा पूर्वतनः नश्यति, ततः अग्रिमः शब्दः इति। यथा अत्र पूर्वमुक्तं वीचीतरङ्गन्यायेन एकः शब्दः उत्पन्नः, सः शब्दान्तरं जनयति, सः शब्दान्तरं जनयति इत्येवं क्रमेण अन्त्यः शब्दः यः अस्ति स एव श्रोत्रेण गृह्यते इति एतेषां मतम्। तत्र विनाशित्वम् उक्तं शब्दस्य विनाशित्वं कथमुच्यते, कथं साध्यते शब्दस्य विनाशित्वं? तत्र अनुमानं क्रियते। तथा हि शब्दः अनित्यः सामान्यवत्वे सति अस्मदादिबाह्येन्द्रियग्राह्यत्वात् घटवत् इति। शब्दस्य विनाशित्वं कथं साध्यते? अनुमानेन साध्यते। शब्दः अनित्यः इति अस्माभिः अनुभूयते। कथं तत्र अनुमानं कथमस्ति? सामान्यवत्वे सति अस्मदादिबाह्येन्द्रियग्राह्यत्वात् घटवत् इति। सामान्यवत्वे सति जातिरस्ति, शब्दत्वं नाम जातिः शब्दे अस्ति।
अस्मदादि बाह्येन्द्रियग्राह्यत्वात् अस्मदादि अस्माकं यद् बाह्येन्द्रियमस्ति श्रोत्रेन्द्रियं तस्मात् ग्राह्यमस्ति तद् घटवत् इति। घटः यथा अस्माभिः प्रत्यक्षेण गृह्यते चक्षुरिन्द्रियेण तद्वत् श्रोत्रेन्द्रियेण नाम बाह्येन्द्रियेण ग्राह्यः अस्ति सः शब्दः। अतः सः शब्दः अनित्यः। शब्दस्य अनित्यत्वं साध्यं। शब्दः अनित्यः इति अस्माभिः साधनीयम्। अनित्यत्वं च विनाशावच्छिन्नस्वरूपवत्वम्। अनित्यत्वम् इत्यस्य किं लक्षणम् इति चेत् तत्र वदति विनाशावच्छिन्नस्वरूपवत्वं। यस्य विनाशः अस्ति तदवच्छिन्नं यत् स्वरूपमस्ति तदेव अनित्यत्वम् इति वदामः। नाम यद् नश्यति तदेव अनित्यम् इति उच्यते। न तु विनाशावच्छिन्न सत्तायोगित्वं। विनाशावच्छिन्न सत्तायोगित्वम् इति लक्षणं वक्तुं न शक्यते। यतः प्रागभावे सत्ताहीने अनित्यत्वाभावप्रसङ्गात्। तस्य अनित्यत्वस्य यः प्रागभावः अस्ति प्रागभावे अत्र ते पूर्वपक्षिणः अन्यत् लक्षणम् उक्तवन्तः। अनित्यत्वम् अस्माभिः किम् उक्तं विनाशावच्छिन्नस्वरूपवत्वं। विनाशस्वरूपं यस्य अस्ति तदेव अनित्यत्वम् इति स्वीकुर्मः। तत्र पूर्वपक्षिणः वदन्ति विनाशावच्छिन्न रूपवत्वम् इति मास्तु विनाशावच्छिन्न सत्तायोगित्वम् इति स्वीकुर्मः। नाम विनाशावच्छिन्ना या सत्ता तादृशं सत्तायोगित्वम् अनित्यत्वम् इति वदामः इति चेत् तत्र सिद्धान्ती वदति विनाशावच्छिन्न सत्तायोगित्वम् इति लक्षणं स्वीकर्तुं न शक्यते। यतः यत्र प्रागभावः भवति तत्र सत्ता न भवति। तत्र सत्ता न भवति चेत् तत्र अनित्यत्वाभावप्रसङ्गः। अनित्यत्वं तत्र नास्ति इति वक्तव्यं स्यात्। प्रागभावः कस्यापि वस्तुनः यत्र प्रागभावः भवति नाम वस्तु यदा न भवति सा अवस्था प्रागभावः। तस्याम् अवस्थायां तत्र किं भवितव्यं वस्तुनः अनित्यत्वं भवेत्। यदि किमपि वस्तु नित्यमिति चेत् तस्य प्रागभावः एव न भवति, सर्वदा भवति वस्तु इदानीम् अनित्यमस्ति। तादृशस्य वस्तुनः प्रागभावः वक्तव्यः। तस्याम् अवस्थायां तस्य वस्तुनः सत्ता नास्ति इत्यतः अनित्यत्वमेव वक्तुं न शक्येत। अतः विनाशावच्छिन्न सत्तायोगित्वम् इति लक्षणं वक्तुं न शक्यते, अपि तु विनाशावच्छिन्न स्वरूपवत्वम् इति लक्षणं वक्तव्यम्। अत्र हेतुः कः उक्तः? अस्मिन् अनुमाने शब्दः अनित्यः सामान्यवत्वे सति अस्मदादिबाह्येन्द्रियग्राह्यत्वात् इति। सामान्यवत्वे सति अस्मदादिबाह्येन्द्रियग्राह्यत्वं हेतुः। केवलम् इति इन्द्रियग्राह्यत्वम् इति यदि केवलं वदामः आत्मनि व्यभिचारः स्यात्। आत्मनि दोषः भवितुमर्हति। केवलम् इन्द्रियग्राह्यत्वम् इति यदि वदामः ज्ञानम् आत्मनि उत्पद्यते। ज्ञानमपि तत्र गृह्येत। इन्द्रियग्राह्यत्वात् इत्युच्यमाने आत्मनि व्यभिचारः स्यात्। आत्मापि इन्द्रियग्राह्यः एव। अतः आत्मापि स्वीकर्तुं शक्येत, अनित्यत्वमपि तस्य वक्तुं शक्येत। अतः आत्मनि व्यभिचारवारणाय किमुक्तम् अत्र लक्षणे बाह्येन्द्रियग्राह्यत्वात् इत्युक्तम्। बाह्येन्द्रियाणि यानि सन्ति तेन आत्मा न गृह्यते। अतः आत्मनः दोषः निवारितः। इन्द्रियग्राह्यत्वात् इत्युच्यमाने आत्मनि व्यभिचारः स्यात्। अतः उक्तं बाह्य इति। बाह्येन्द्रियग्राह्यत्वात् इत्यनेन। मनः तु अन्तरिन्द्रियं, बाह्येन्द्रियं न। अतः बाह्येन्द्रियग्राह्यत्वात् इति कथनात् आत्मनि दोषः निवारितः। एवमपि योगिबाह्येन्द्रिये ग्राह्ये परमाण्वादौ व्यभिचारः स्यात्। भवद्भिरुक्तं बाह्येन्द्रियग्राह्यम् इति, किन्तु ये योगिनः सन्ति तैः परमाणवः गृह्यन्ते इति नैयायिकाः स्वीकुर्वन्ति। योगिबाह्येन्द्रियेण ग्राह्ये परमाण्वादौ व्यभिचारः स्यात्। परमाणुः योगिना गृह्यते,
तदपि बाह्येन्द्रियेण एव गृह्यते। अतः बाह्येन्द्रियग्राह्यत्वात् इति कथनात् यदि अस्मदादिबाह्येन्द्रिय इत्यनुक्त्वा केवलं सामान्यवत्वे सति बाह्येन्द्रियग्राह्यत्वात् इति कथने सति परमाणूनां योगिबाह्येन्द्रियग्राह्यत्वात् तत्र व्यभिचारदोषः स्यात्। अतः किमुक्तं योगिनिरासार्थम् उक्तम् अस्मदादि इति। अस्मदादिबाह्येन्द्रियग्राह्यत्वं तु परमाणोः नास्ति, केवलं योगिनामेव। अतः अत्र दोषो नास्ति। अस्मदादिबाह्येन्द्रिय इति कथनात् दोषो नास्ति। किं पुनर्योगिसद्भावे प्रमाणम्? अस्तु, योगिनः सन्ति इत्यत्र किं प्रमाणम् इति पूर्वपक्षी पृच्छति। तदा तत्र सिद्धान्ती समाधानं वदति। उच्यते परमाणवः कस्यचित् प्रत्यक्षाः प्रमेयत्वात् घटवत् इति। परमाणवः सन्ति अङ्गीकृताः, ते कस्यचित् प्रत्यक्षाः भवेयुः। किमर्थं? प्रमेयत्वात् घटवत् इति। यथा घटः प्रमेयः, सः सर्वेषां प्रत्यक्षः अस्ति, तथैव परमाणवः अपि कस्यचित् प्रत्यक्षाः भवितुमर्हन्ति एव प्रमेयत्वात्। तथापि सामान्यादिना व्यभिचारः। केवलं यदुक्तम् अत्र सामान्यवत्वे सति अस्मदादिबाह्येन्द्रियग्राह्यत्वात् इति सामान्यवत्वे सति इति न वदामः, तदा सामान्यादिना व्यभिचारः भवति। अस्मदादिबाह्येन्द्रियग्राह्यत्वात् इति केवलं यदि उच्यते, या जातिः नैयायिकैः स्वीक्रियते सा जातिः इन्द्रियग्राह्या एव। अतः जातेरपि ग्रहणं भवति। तत्र दोषः निवारणीयः। अतः उक्तं सामान्यवत्वे सति। नैयायिकानाम् एतदपि मतमस्ति, सामान्यादित्रयस्य निस्सामान्यत्वात्। सामान्यविशेषसमवाय इति एतानि त्रीणि सन्ति, तेषु पुनः जातिः नाङ्गीक्रियते सामान्यादित्रयस्य निस्सामान्यत्वात्। अतः अत्र लक्षणकथने किम् उक्तं? सामान्यवत्वे सति। सामान्यवत्वम् इत्युक्तं नाम जातियुक्तत्वम् इति। इदं यत् सामान्यम् उक्तमत्र सामान्यादिना व्यभिचारः इति, नाम सामान्य इति विषये दोषः भवति इति। इदानीं सः दोषः नास्ति। यतः अत्र लक्षणे किम् उक्तं? सामान्यवत्वे सति, नाम जातियुक्तत्वम् इति उक्तं। जातौ पुनः जातिः नाङ्गीक्रियते। अतः सामान्यम् इत्यत्र दोषः भवति इति यद् आपादनं कृतं तत् न सम्भवति। अतः शब्दस्य अनित्यत्वं कथं साधितम्? अनुमानप्रमाणेन। शब्दः अनित्यः सामान्यवत्वे सति अस्मदादि बाह्येन्द्रियग्राह्यत्वात् घटवत् इत्यनुमानेन शब्दस्य अनित्यत्वं साधितम्। तदनन्तरं बुद्धिसुखदुःख इच्छाद्वेषप्रयत्नाः अत्र उच्यन्ते। एकैकस्य लक्षणमपि सः वदति। बुद्धिः सुखं दुःखम् इच्छा द्वेषः प्रयत्नः इति एकैकं गुणं सः संक्षेपेण निरूपयति। एते सर्वे प्रसिद्धाः एव सन्ति, तथापि तत्र सामान्यतः तेषां लक्षणम् उच्यते। बुद्धिः तु प्रसिद्धा एव अस्ति। अर्थप्रकाशो बुद्धिः। ये अस्माकं पुरतः विद्यमानाः पदार्थाः सन्ति, अर्थः इति पदेन ते गृह्यन्ते। तेषां या प्रकाशिका अस्ति सा बुद्धिः। ज्ञानं येन जायते, नाम अर्थप्रकाशः यस्मात् जायते, सा एव बुद्धिः। सुखं नाम किम् इति चेत् सः तत्र उत्तरं ददाति। प्रीतिः सुखम्। सर्वात्मनाम् अनुकूलवेदनीयं। सर्वेषामपि मनुष्याणाम् अथवा प्राणिनां यद् अनुकूलवेदनीयम् अस्ति तदेव सुखं। प्रीतिः सुखम् इति सुखस्य लक्षणम् उक्तं। तर्हि दुःखस्य लक्षणं किं? पीडा दुःखं। सर्वात्मना प्रतिकूलवेदनीयम्।
रागः इच्छा, इच्छायाः लक्षणं किं? रागः इत्यर्थः। द्वेषस्य लक्षणं किं? क्रोधः। प्रयत्नस्य लक्षणं किम्? उत्साहः। बुद्ध्यादयः षट् मानसप्रत्यक्षाः। एते षट् ये सन्ति, बुद्धिः, सुखं दुःखम्, इच्छा द्वेषः प्रयत्नः इत्येते सर्वेपि मानसप्रत्यक्षाः, मनसः प्रत्यक्षविषयाः इति उक्त्वा धर्माधर्मयोः लक्षणं वदति। धर्माधर्मौ सुखदुःखयोः असाधारणकारणे धर्माधर्मौ। सुखं दुःखं वा यदस्ति तयोः सुखदुःखयोः असाधारणकारणे, असाधारणं कारणं यद्वयमस्ति तद्वयं किं? धर्मः अधर्मश्च। धर्मेण सुखं जायते, अधर्मेण दुःखं जायते। तौ च अप्रत्यक्षौ अपि आगमगम्यौ अनुमानगम्यौ च। एतौ उभौ अपि अप्रत्यक्षौ, धर्मस्य अधर्मस्य च प्रत्यक्षं न सम्भवति, न दृश्यते। तथापि आगमगम्यौ, वेदेन अस्माभिः तेषाम् अस्तित्वं ज्ञायते। अनुमानगम्यौ च, अनुमानेनापि एतयोः साधनं क्रियते, धर्माधर्मयोः। किम् अनुमानं क्रियते? देवदत्तस्य शरीरादिकं देवदत्तविशेषगुणजन्यं कार्यत्वे सति देवदत्तभोगहेतुत्वात् देवदत्तप्रत्ययजन्यवस्तुवत् प्रयत्नजन्यवस्तुवत् यश्च शरीरादिजनकम् आत्मविशेषगुणः स एव धर्मः अधर्मश्च प्रयत्नादीनां शरीरादि अजनकत्वात् इत्यनुमानेन धर्माधर्मो साध्यते। देवदत्तस्य शरीरमस्ति, देवदत्तस्य शरीरादिकम् अस्ति। शरीरादिकं देवदत्तविशेषगुणजन्यं, देवदत्तस्य ये विशेषगुणाः तेन जन्याः। कथम् उच्यते इत्युक्ते कार्यत्वे सति देवदत्तभोगहेतुत्वात्। देवदत्तस्य यः भोगः, सुखदुःखभोगः यः अस्ति तस्य कारणं किमपि स्यादेव। तस्य किं कारणम् इत्युक्ते देवदत्तस्य शरीरादिकमस्ति, शरीरादिकं तस्य किमपि कारणं स्यादेव। कार्यत्वे सति यद्यत् शरीरमस्ति, कार्यरूपं शरीरं देवदत्तभोगहेतुत्वात् तत् सुखं वा दुःखं प्रति वा कारणमस्ति। अतः किमपि स्यादेव। देवदत्तप्रयत्नजन्यवस्तुवत्, देवदत्तः प्रयत्नेन किमपि वस्तु यदा जनयति तद्वत् एतदपि देवदत्तविशेषगुणजन्यं शरीरादिकं। यश्च शरीरादिजनकः आत्मविशेषगुणः, यः शरीरादिजनकः आत्मविशेषगुणः स एव धर्मः अधर्मश्च, स एव धर्मः अधर्मश्च इति धर्मः अधर्मश्च साधितः। प्रयत्नादीनां शरीरादि अजनकत्वात्, प्रयत्नः यः अस्ति तेषां शरीरजनकत्वं नास्ति। अतः देवदत्तस्य शरीरम् अस्ति, तस्य किमपि कारणं स्यादेव। अतः धर्मः अधर्मश्च तत्र कारणम् इति अनुमानप्रमाणेन देवदत्तस्य शरीरादिकं देवदत्तविशेषगुणजन्यं कार्यत्वे सति देवदत्तभोगहेतुत्वात् इति अनुमानेन धर्मस्य अधर्मस्य च साधनं क्रियते। तदनन्तरं संस्कारः इति कञ्चन गुणं निरूपयति। संस्कारः त्रिविधः: वेगः, भावना, स्थितिस्थापकश्च इति। तत्र वेगः पृथिव्यादिचतुष्टयवृत्तिः क्रिया हेतुश्च। वेगः इति यः अस्माभिः प्रसिद्धः अस्ति लोके व्यवहारः स एव अत्रापि स्वीक्रियते। तत्र वेगः पृथिव्यादिचतुष्टयवृत्तिः, पृथिवी, अप, तेजः, वायुः इति एतेषु चतुर्षु अपि वेगः अस्ति। क्रियाहेतुश्च, यां कमपि क्रियां प्रति कारणमस्ति अयं वेगः। वेगः अस्ति चेदेव क्रिया तत्र शीघ्रं भवति, मन्दं भवति इति वयं व्यवहारं कुर्मः। तदनन्तरं सः कथयति भावना इति।
नाम अत्र संस्कारस्य त्रैविध्यं सः वदति। संस्कारः इति यः गुणः अस्ति सः त्रिविधः। वेगः इति कश्चन संस्कारः, भावना इति कश्चन संस्कारः, स्थितिस्थापकश्च इति कश्चन संस्कारः। वेगः तु अत्यन्तं प्रसिद्धः, अस्माभिः ज्ञातः एव। भावनाख्यसंस्कारः यः अस्ति सः आत्ममात्रवृत्तिः, अनुभवजन्य स्मृतिहेतुः। भावना इति कश्चन संस्कारः नैयायिकैः स्वीक्रियते। अयं भावना इत्याख्यः संस्कारः आत्ममात्रवृत्तिः, आत्मनि एव अस्ति इयं भावना। अनुभवजन्यः, अनुभवेन भावना जन्यते। स्मृतिहेतुः, सा भावना स्मृतिं प्रति कारणम्। स च उद्बुद्ध एव स्मृतिं जनयति। उद्बोधश्च सहकारिलाभात्। सहकारिणश्च संस्कारस्य सदृशदर्शनादयः। यथा उक्तं सदृश अदृष्टचिन्ताद्याः स्मृतिबीजस्य बोधकाः इति। अत्र एतैः भावना इति कश्चन विशेषः स्वीक्रियते। भावनाख्यसंस्कारः आत्ममात्रवृत्तिः, अनुभवजन्यः स्मृतिहेतुः। भावना इति कश्चन संस्कारः अस्ति, संस्कारस्य एकः विधः, भावना इति तस्य नाम। भावनाख्यसंस्कारः स च संस्कारः आत्ममात्रवृत्तिः, आत्मन्येव अस्ति। अनुभवजन्यः, अनुभवेन तज्जायते, स्मृतिहेतुः। तर्हि सा भावना सर्वदा एव भवति वा सा इति प्रश्ने सति सः वदति स च उद्बुद्ध एव स्मृतिं जनयति। यदि उद्बुद्धः अस्ति सः एव स्मृतिं जनयति। उद्बोधश्च सहकारिलाभात्। तर्हि उद्बोधः कथं जनयति, स्मृतिः कथं जायते तत्र इति प्रश्ने सति तत्र उत्तरं सः वदति। उद्बोधश्च सहकारिलाभात्। किमपि वस्तु अस्माभिः दृश्यते चेत् एतद् वस्तु पूर्वं कदाचित् दृष्टम् इति यथा अस्माकं स्मरणं भवति, तथैव अत्र उद्बोधश्च सहकारिलाभात्। सहकारिणश्च, सहकारी कथं ज्ञायते तत्र, सहकारिणश्च संस्कारस्य सदृशदर्शनादयः। एकं वस्तु दृष्ट्वा तत् सदृशम् अन्यत् वस्तु यदा वयं स्मरामः तदा एव तत्र स्मृतिः भवति, स्मरणं भवति। यथा उक्तं प्रसिद्धं वाक्यमपि अस्ति, सदृश अदृष्टचिन्ताद्याः स्मृतिबीजस्य बोधकाः इति। स्मृतिः यदि भवितव्या, स्मरणं यदि भवितव्यं, तत्र किं कारणं भवति, सदृशम् अस्माभिः द्रष्टव्यं भवति। अतः एव अत्र उक्तं सहकारिणश्च, संस्कारस्य सहकारी कः, सदृशदर्शनादि। सदृशं यदि अन्यत् वस्तु यदा वयं पश्यामः तेन तत्र उद्बोधः भवति। उद्बुद्ध एव स्मृतिं जनयति। तादृशः उद्बुद्धः पदार्थः एव स्मृतिं प्रति जनयति। अतः भावना इति कश्चन संस्कारः अत्र नैयायिकैः स्वीकृतः। अपरः संस्कारः उक्तः तृतीयः, स्थितिस्थापकः। स्थितिस्थापकः इति प्रसिद्धम् इति उदाहरणं स्वीकरणीयम्। आङ्ग्लभाषायां रब्बर् इति यद् वस्तु अस्ति, यदा तद् आकृष्य वयं त्यजामः, पूर्वतना या स्थितिः भवति सा एव स्थितिः पुनरपि तस्य भवति। एतदेव नैयायिकैः स्थितिस्थापकः इत्युच्यते। सः स्थितिस्थापकः स्पर्शवद् विशेषवृत्तिः। अत्र एतैः उदाहरणं दर्शितम्। अन्यथाभूतस्य स्वाश्रयस्य धनुरादेः पुनस्तथैव स्थापकः। यदा धनुः प्रयुज्यते, धनु आकर्षणं कृत्वा यदा त्यजामः, अन्यथाभूतस्य स्वाश्रयस्य धनुरादेः, धनु आकर्षणानन्तरम् अन्यथाभूतः यः स्वाश्रयः तस्य पुनः तथैव स्थापकः। तस्य गुणस्य किं नाम स्थितिस्थापकः। सः स्थितिस्थापकः यः संस्कारः अस्ति, स्पर्शवत् विशेषवृत्तिः। सः स्पर्शयुक्तवस्तुषु विशेषवृत्तिः। अतः संस्कारः त्रिविधः उक्तः, वेगः, भावना, स्थितिस्थापकः इति। इत्येवं बुद्ध्यादयः धर्मान्ताः, भावना च आत्मविशेषगुणाः। एते
एते ये सन्ति बुद्ध्यादयः धर्म अन्ताः धर्माधर्मपर्यन्ताः भावना च एते भावनापर्यन्ताः आत्मविशेषगुणाः इति एते आत्मनः विशेषगुणाः इत्येवं गुणाः उक्ताः। गुणनिरूपणम् एतावता कृतम् अत्र तर्कभाषाग्रन्थे। तदनन्तरं कर्मणः निरूपणं करोति। द्रव्यगुणकर्म इति क्रमेण निरूपणं प्रचलति। अत्र गुणाः निरूपिताः। तदनन्तरं कर्म निरूपयति। इदानीं कर्म उच्यते। कर्म इत्यस्य किं लक्षणं? कर्म नाम क्रिया इत्यर्थः। इदानीं कर्म उच्यते। चलनात्मकं कर्म यत् चलनात्मकमस्ति तदेव कर्म इति उच्यते। गुण इव द्रव्यमात्रवृत्ति। यथा गुणाः केवलं द्रव्ये भवन्ति तथा कर्माणि अपि द्रव्यमात्रवृत्ति। गुण इव द्रव्यमात्रवृत्ति एतत् कर्म। अविभुपरिमाणेन मूर्तत्व अपरनाम्ना सह एकार्थसमवेतम्। इदं यत् कर्म अस्ति अविभुपरिमाणेन मूर्तत्व अपरनाम्ना सह एकार्थसमवेतम्। पूर्वसंयोगनाशे सति उत्तरसंयोगहेतुश्च इति वदति। कर्मणः कर्म कुत्र भवति इत्युक्ते मूर्तपदार्थेषु कर्म भवति। मूर्तपदार्थाः के? पृथिवी, अप्, तेजः, वायुः, मनः इति एते मूर्तपदार्थाः। तेषाम् अन्यद् नाम अस्ति अविभु इति। ते विभुपदार्थाः न। पृथिवी, अप्, तेजो, वायु, मनांसि ते मूर्ताः इति उच्यन्ते। अविभुपरिमाणेन मूर्तत्व अपरनाम्ना सह एकार्थसमवेतम्। तैः सह कर्म समवायसम्बन्धेन भवति। अस्माभिः समवायनिरूपणेऽपि पठितं क्रियाक्रियावतोः समवायसम्बन्धः इति। तच्च कर्म कीदृशं भवति इत्युक्ते पूर्वसंयोगनाशे सति उत्तरसंयोगहेतुः। क्रिया कथं भवति? एकस्य संयोगस्य नाशः भवति, अग्रिमस्य संयोगस्य कारणं भवति इत्येवं कर्म भवति। एतत्तु कर्म क्रिया इति प्रसिद्धमेव। नैयायिकाः पञ्चविधं कर्मणः पञ्चधा कर्मणः विभागं कुर्वन्ति। उत्क्षेपणम्, अपक्षेपणम्, आकुञ्चनं, प्रसारणं, गमनम् इति पञ्च उक्तानि। तत्र उत्क्षेपणं नाम उपरि गमनं। यदा कन्दुकं वयम् उपरि क्षिपामः, उपरि ऊर्ध्वदेशगमनं यदस्ति तदेव उत्क्षेपणं। तथैव अपक्षेपणम् अधोदेशगमनम्, आकुञ्चनं, प्रसारणं। प्रसारणम् इत्यस्य प्रसिद्धं वयम् अर्थं जानीमः। प्रसारणस्य विरुद्धक्रिया एव आकुञ्चनम्। एकत्र सङ्कोचः तदेव आकुञ्चनं। प्रसारणं तस्य विरुद्धपदम् आकुञ्चनम् इत्यस्य। तदनन्तरं गमनम् इत्येवं पञ्चधा कर्म विभक्तं। तर्हि भ्रमणमस्ति खलु, भ्रमणं कुत्र अन्तर्भवति? भ्रमणमपि काचित् क्रिया अस्ति खलु इत्युक्ते भ्रमणादयस्तु गमनेनैव गृह्यन्ते। भ्रमणम् इति पृथक् अस्माभिः न स्वीक्रियते। गमनम् इति यत् पञ्चविधमस्ति कर्म, तत्र पञ्चमे एव अन्तर्भावं वयं कुर्मः। अतः भ्रमणं नाम तदपि गमनमेव। इत्येवं कर्म निरूपितम्। तदनन्तरं सामान्यं निरूपयति। वस्तुतः अयं विषयः आरम्भेव निरूपणीयः आसीत्, किन्तु एतावता विलम्बेन ग्रन्थस्य अन्ते अत्र सामान्यनिरूपणं करोति। सामान्यं नाम जातिः, वयं सर्वे जानीमः। सामान्यम् अनुवृत्तिप्रत्ययहेतुः सामान्यं। द्रव्यादित्रयवृत्ति नित्यमेकम् अनेकानुगतं च। तद्विविधं परम् अपरञ्च। परं सत्ता बहुविषयत्वात्, स च अनुवृत्तिमात्रहेतुत्वात् सामान्यमात्रम्। अपरं द्रव्यत्वादि अल्पविषयत्वात्, तच्च व्यावृत्तेरपि हेतुत्वात् सामान्यविशेषः। अत्र कश्चिदाह
व्यक्तिव्यतिरिक्तं सामान्यं नास्ति। अत्र ब्रूमः किम् आलम्बना तर्हि भिन्नेषु विलक्षणेषु गोपिण्डेषु एकाकारा बुद्धिः विना सर्वानुगतम् एकं किञ्चित् तदेव सामान्यमिति। ननु तस्य व्यावृत्तिकृता एकाकारा बुद्धिरस्ति। तथा हि सर्वेष्वपि गोपिण्डेषु अगोपिण्डेभ्यः व्यावृत्तिरस्ति। तेन अगोव्यावृत्तिविषयः एव अयम् एकाकारप्रत्ययः अनेकेषु गोपिण्डेषु न तु विधिरूप गोत्वसामान्यविषयः। नैवं विधिमुखेनैव एकाकारप्रत्ययस्फुरणा इति सामान्यनिरूपणं करोति। सामान्यं नाम किं? सामान्यं नाम जातिः। वयं प्रसिद्धं जातिं जानीमः। घटः इति बहवः घटाः यदा भवन्ति सर्वेषां घटानां ज्ञानार्थं वयं कथम् अस्माकं घटज्ञानं भवति? घटत्वम् इति काचित् जातिरस्ति। तेन सर्वेषां घटानां ज्ञानम् अस्माकं भवति। अनुवृत्तिप्रत्ययहेतुः सामान्यम्। अनुवृत्तिप्रत्ययः अयं घटः अयं घटः अयं घटः इति सर्वत्र या बुद्धिः अस्माकं जायते तस्य सर्वस्य कथं मिलित्वा अस्माकं ज्ञानं भवति? घटत्वम् इति यदा अस्माभिः ज्ञायते ओ सर्वेषु घटेषु घटत्वमस्ति। अतः अनुवृत्तिप्रत्ययहेतुः यः अस्ति तदेव सामान्यम् इति। तदेव सः निरूपयति। द्रव्यादित्रयवृत्ति द्रव्यं गुणः कर्म इति त्रिषु एव सामान्यमस्ति। किं सामान्यस्य लक्षणम् इत्युक्ते सः वदति नित्यम् एकम् अनेकानुगतं च। नित्यं सामान्यं नित्यं तस्य नाशः नास्ति। अनेकानुगतम् अनेकेषु पदार्थेषु वर्तते। अनुगतम् अयं गौः अयं गौः अयं गौः इति अनुगतज्ञानम् अस्माकं भवति। तदा वयं चिन्तयामः एतेषु सर्वेषु गोषु गोत्वम् इति अस्ति। गोत्वम् इति यदस्ति एषा गोत्वजातिः। तदेव सामान्यम् इति कथ्यते। नित्यं तच्च नित्यम् एकं तच्च एकम्। घटाः बहवः सन्ति किन्तु घटत्वम् एकमेव। अनेक अनुगतम् अनेकेषु घटेषु विद्यमानम्। तादृशं यत् सामान्यमस्ति नैयायिकाः वदन्ति द्विविधम् अस्ति परम् अपरञ्च। नैयायिकाः सामान्यस्य नाम जातेः विभागं कुर्वन्ति। परजातिः अपरजातिः इति विभागः क्रियते। परजातिः का इत्युक्ते सत्ताजातिः। ते एवं स्वीकुर्वन्ति नैयायिकाः सत्ता इति काचित् जातिरस्ति सामान्यमस्ति। कुत्र अस्ति सा सत्ता? द्रव्ये गुणे कर्मणि च इति त्रिषु एव सत्ता इति जातिरस्ति। बहुविषयत्वात् बहुविषया नाम समग्रं जातिः कुत्र अस्ति इति प्रश्ने सति सत्ताजातिः इति ते स्वीकुर्वन्ति। सत्ताजातिः कुत्र अस्ति इत्युक्ते द्रव्ये गुणे कर्मणि अस्ति इति त्रिषु सत्ताजातिः स्वीक्रियते। बहुविषयत्वात् समग्रः अपि यदि वयं पदार्थं सर्वानपि पदार्थान् यदा पश्यामः अत्यन्तम् अधिकाः के पदार्थाः सन्ति इत्युक्ते ते तानि सर्वाणि प्रायः द्रव्याणि एव गुणाः एव कर्म एव। अतः बहुविषयत्वात् सत्ताजातिः तैः स्वीक्रियते। स च अनुवृत्तिमात्रहेतुत्वात् सामान्यमात्रम्। सः अनुवृत्तिमात्रहेतुः सामान्यमात्रम् तदेव पुनः स्पष्टीकरोति। अतः नैयायिकमते सत्ताजातिः इत्यस्ति। सत्ताजातिः सर्वत्र अस्ति। सर्वत्र इत्यस्य कः अर्थः? द्रव्यादित्रिकवृत्तिः द्रव्यं गुणः कर्म इति त्रिषु सत्ताजातिः अस्ति। अपरजातिः का तर्हि? अपरजातिः इत्युक्ते यत्र न्यूनदेशवृत्तित्वम् इति ते वदन्ति। अल्पविषयत्वात् द्रव्यत्वं घटत्वम् इत्यादि यद् अल्पदेशवृत्तिः यदस्ति सा सर्वापि अपरजातिः इति वदन्ति। तच्च व्यावृत्तेरपि हेतुत्वात् सामान्यविशेषः इति तदेव तमेव विषयं स्पष्टीकरोति। अतः जातिः द्विधा परा अपरा च। परजातिः अपरजातिः। परजातिः का?
परजातिः अधिकदेशवृत्ति बहुविषयत्वं सत्ताजातिः इति तस्य नाम। सत्ताजातिः कुत्र कुत्र अस्ति? द्रव्ये गुणे कर्मणि च अस्ति। न्यूनदेशवृत्तिः या अस्ति जातिः सा अपरजातिः इति नैयायिकानां मतम्। अत्र कश्चन अत्र पूर्वपक्षं करोति। भवद्भिः यदुक्तं सामान्यमिति जातिः इति भवन्तः यत् वदन्तः सन्ति सः जातिः नास्त्येव। व्यक्तिव्यतिरिक्तं सामान्यं नास्ति। व्यक्तिः एव अस्ति खलु, पुनः जातिः इति किमर्थं स्वीकरणीयम् इति कश्चित् पृच्छति। व्यक्तिव्यतिरिक्तं सामान्यं नास्ति इति पूर्वपक्षः। अत्र ब्रूमः नैयायिकाः वदन्ति, अत्र सिद्धान्तं वदन्ति। किम् आलम्बना तर्हि? भिन्नेषु विलक्षणेषु गोपिण्डेषु एकाकारा बुद्धिः सर्वमनुगतं सर्वानुगतम् एकं किञ्चिदिति। गोपिण्डेषु तत्र गावः यदा पश्यामः एकाकारा बुद्धिः अस्माकं जायते खलु। या बुद्धिः जायते सर्वानुगतम् एकं किञ्चित् ज्ञानम् अस्माभिः जायते। कीदृशेषु? भिन्नेषु विलक्षणेषु गोपिण्डेषु। गावः भिन्नाः भवन्ति, विलक्षणाः भवन्ति, तथापि अस्माकं बुद्धौ एकाकारा बुद्धिः जायते। सर्वानुगतम् एकं किञ्चित् किमपि गोत्वम् अस्ति इति अस्माकं बुद्धिः जायते। तदेव सामान्यं। तदेव अस्माभिः सामान्यं जातिः इति पदेन उच्यते। ननु तस्य व्यावृत्तिकृता एकाकारा बुद्धिरस्ति। तथा पूर्वपक्षं सः पुनः करोति। तथा जातिः इति किमर्थं स्वीकरणीयं? व्यावृत्तिकृता, एतद् अन्यस्मात् भिन्नं, शुनकात् भिन्नम् अथवा अश्वात् भिन्नम् इति व्यावृत्तिकृत एकाकारा बुद्धिः इत्येव स्वीक्रियतां। किमर्थं पृथक् जातिः इति स्वीक्रियते? तथा हि सर्वेष्वपि गोपिण्डेषु अगोपिण्डेभ्यः व्यावृत्तिरस्ति। सर्वेष्वपि गोपिण्डेषु गोशरीरेषु अगोपिण्डेभ्यः गो अतिरिक्त शरीरेभ्यः व्यावृत्तिरस्ति। तेषां भेदः अस्माभिः ज्ञायते। तेन अगोव्यावृत्तिविषयः एव अयम् एकाकारः प्रत्ययः नाम ज्ञानम् अनेकेषु गोपिण्डेषु। न तु विधिरूपगोत्वसामान्यविषयः नैवं विधिमुखेनैव एकाकारप्रत्ययस्फुरणात्। सः पूर्वपक्षी पुनः पृच्छति, एकाकारा बुद्धिः जायते खलु, तेन व्यावृत्तिः भवति। एषा अयम् अश्वः न, अयं शुनकः न इति एकाकारा बुद्धिः या जायते, एकाकारा बुद्धिः, अयं गौः इति एकाकारा बुद्धिर्जायते। तेन तया बुद्ध्या किं क्रियते? गोपिण्डेषु गोशरीरेषु अगोपिण्डेभ्यः व्यावृत्तिरस्ति। अयम् अश्वः न, अयम् अन्य प्राणी न इति व्यावृत्तिर्जायते। अतः अगोव्यावृत्तविषयः एव एकाकारप्रयत्नः इति अङ्गीक्रियतां। किमर्थं सामान्यमिति नूतनं गोत्तो जातिः इति किमर्थं स्वीकरणीयम् इति सः पृच्छति। न तु विधिरूपगोत्वसामान्यविषयः। विधिरूपगोत्वम् इति कुत्रापि नास्ति खलु। एवं गोः अयं गौः इति ज्ञातव्यम् इति विधिः कुत्रापि नास्ति खलु इति पूर्वपक्षी आक्षेपं करोति। तदा सिद्धान्ती नैयायिकः वदति, नैवं तथा वक्तुं न शक्यते। विधिमुखेनैव एकाकारप्रत्ययस्फुरणात्। वस्तुतः तत्र विधिर्भवत्येव। अयं गौः इति एकाकारः यदा स्फुरति तादृशं ज्ञानं जायते, तद् विधिमुखेनैव जायते। अतः तत्र एकाकारा बुद्धिः इति केवलं न स्वीकरणीयं। सामान्यं नित्यम् एकम् अनेकानुगतम् इति सामान्यं जातिः, गोत्वजातिः, अश्वत्वजातिः एव अस्माभिः स्वीकरणीया, सा च नित्या इत्येवं क्रमेण सामान्यनिरूपणं कृतम्। तदनन्तरं विशेषं निरूपयति। अग्रिमकक्षायां विशेषनिरूपणं पश्यामः। मङ्गलश्लोकेन समापयामः। बालोऽपि यो न्यायलये प्रवेशम् अल्पेन वाञ्छत्यलसश्रुतेन संक्षिप्य युक्त्यन्विततर्कभाषा प्रकाश्यते तस्य कृते मयेष। सर्वेभ्यः धन्यवादः। शुभदिनम्।